अदाहमुत्तरं देव्या पुनरुक्तससम्भ्रम दवस्नेहान्नरव्याघ्र वै एवं बहुविधं वास्यो रामो दाशरथिस्त्वया यथा मामाज्ञया शीघ्रं हत्वा रावणमाहवे यति वा मन्यसे वीर वसैकाः मरिन्दम कस्मिंश्चित् संवृते देशे विश्रान्त श्लोकमिष्यसि मम चाप्यल्पभाग्याया सन्निध्ययात्तव वानर अस्य शोकविभागस्य मुहूर्तं स्यात् विमोक्षणं गते हि द्वयि विक्रान्ते पुनरागमनाय वै प्राणनामाभि सन्देहो मम स्यान्नात्र संशय द्वादशज्ञज शोको भूयो मां परिधावये दुःखात् दुःखपराभूतां दुर्गदां दुःखभागिनीम् अयं च वीर सन्देहस्तिष्ठतीव ममाकृत सुमहामस्त्वत् सहायेषु हर्यरूषेषु हरीश्वर गतं नु खलु दुष्पारं धरिष्यन्ति महोदतीं दानि ऋषैस्ज्ञानी दौवा नरवरात्मजौ त्रायानमेव भूतानां सागरस्य लङ्घने शक्तिक्षयाद् वैनदेयस्य वायोर्वा तव वानग तदस्मिन् कार्यनिर्योगे विरैवं दुरतिक्रमे किं पश्यसि समाधानं दौहि कार्यविदाम्बरः काममस्य त्वमेवैक कार्यस्य परिसाधने।